ॐ नमो भगवते वासुदेवाय। अथ द्वाविंशोऽध्यायः। श्रीशुक उवाच हेमन्ते प्रथमे मासि नन्दव्रजकुमारिकाः चेरुर्हविष्यं भुञ्जानाः कात्यायन्यर्चनव्रतम् आप्लुत्यां भसिकालिन्द्या जलान्ते चोदितेरुणे कृत्वा प्रतिकृतिं देवी मानरचुरनृपसैकतीं गन्धैर्माल्यैः सुरभिर्बलिभिर्धूपदीपकैः उच्चावचैश्चोपहारैः प्रवालफलतण्डुलैः कात्यायनि महामाये महायोगिन्यधीश्वरी नन्दगोपसुतं देवी पतिं मे कुरुते नमः इति मन्त्रं जपन्त्यस्ताः पूजां चक्रुः कुमारिकाः। एवं मासं व्रतं चेरुः कुमार्यः कृष्णचेतसः भद्रकालीं समानर्चुर्भूयान्नन्दसुतः पतिः उषस्युत्थाय गोत्रैः स्वैरन्योन्याबद्धबाहवः कृष्णमुच्चैर्जगुर्यान्त्यः कालिन्द्यां स्नातुमन्वहं नद्यां कदाचिदागत्य तीरे निक्षिप्य पूर्ववत् वासांसि कृष्णं गायन्त्यो विजह्रुः सलिले मुदा भगवांस्तदभिप्रेत्य कृष्णो योगेश्वरेश्वरः वयस्यैरावृतस्तत्र गतस्तत्कर्मसिद्धये तासां वासांस्युपादाय नीपमारुह्य सत्वरः असद्भिः प्रहसन् बालैः परिहासमुवाचः अत्रागत्या बलाः कामं स्वं स्वं वासः प्रगृह्यतां सत्यं ब्रवाणि नो नर्म यद्यूयं व्रतकर्षिताः न मयोदितपूर्वं वा अनृतं तदिमे विदुः एकैकसः प्रतीच्छध्वं सहैवोतसु मध्यमाः। यहाँ पर दष्ट्वा नहीं है, दृष्ट्वा। तस्य तत्क्ष्वेलितं दृष्ट्वा गोप्यः प्रेम परिप्लुताः व्रीडिताः प्रेक्ष्य चान्योन्यं जातः सा न निर्ययुः एवं ब्रुवति गोविन्दे नर्मणा क्षिप्तचेतसः आकण्ठमग्नाः शीतोदे वेपमानास्तमब्रुवन् मानयं भोः कृथास्त्वां तु नन्दगोपसुतं प्रियं जानीमोऽङ्गव्रजश्लाघ्यं देहि वासांसि वेपिताः श्यामसुन्दरते दास्यः करवाम तवोदितं देहि वासांसि धर्मज्ञ नो चेदराज्ञे ब्रुवामहे। श्रीभगवानुवाच भवत्यो यदि मे दास्यो मयोक्तं वा करिष्यथ अत्रागत्य स्ववासांसि प्रतीच्छन्तु शुचिस्मिताः ततो जलाशयात् सर्वा दारिकाः शीतवेपिताः पाणिभ्यां योनिमाच्छाद्य प्रोत्तेरुः शीतकर्षिताः भगवानाहता वीक्ष्य शुद्धभावप्रसादितः स्कन्धे निधाय वासांसि प्रीतः प्रोवाच सस्मितं यूयं विवस्त्रा यदपो धृतव्रता व्यगाहतैतत्तदुदेवहेलनं बद्ध्वाञ्जलिं मूर्ध्न्यपनुत्तयें हसः कृत्वा नमोऽधो वसनं प्रगृह्यताम् इत्यच्युतेनाभिहिता व्रजाबला मत्वा विवस्त्रा प्लवनं व्रतच्युतिं तत्पूर्तिकामास्तदशेषकर्मणां साक्षात्कृतं नेमुरवद्यमृग्यतः
तास्तथा वनता दृष्ट्वा भगवान् देवकीसुतः वासांसि ताभ्यः प्रायच्छत् करुणस्तेन तोषितः। दृढं प्रलब्धास्त्रपया च पिताः प्रस्तोभिताः क्रीडनवच्चकारिताः वस्त्राणि चैवापहृतान्यथाप्यमुं तानाभ्यसूयन् प्रियसङ्गनिर्वृताः परिधाय स्ववासांसि प्रेष्ठसङ्गमसज्जिताः गृहीतचित्ता नो चेलुस्तस्मिन् लज्जायिते क्षणाः तासां विज्ञाय भगवान् स्वपादस्पर्शकाम्यया धृतव्रतानां सङ्कल्पमाह दामोदरो बलाः सङ्कल्पो विदितः साध्व्यो भवतीनां मदर्चनं मयानुमोदितः सोऽसौ सत्यो भवितुमर्हति न मय्यावेशितधियां कामः कामाय कल्पते भर्जिता क्वथिता धाना प्रायो बीजाय नेष्यते याता बलाव्रजं सिद्धा मयेमारंस्यथ क्षपाः यदुद्दिश्य व्रतमिदं चेरुरार्यार्चनं सतीः श्रीशुक उवाच इत्यादिष्टा भगवता लब्धकामाः कुमारिकाः ध्यायन्त्यस्तत्पदाम्भोजं कृच्छ्रान्निर्विविशुर्व्रजम् अथ गोपैः परिवृतो भगवान् देवकीसुतः वृन्दावनादगतो दूरं चारयन् गाः सहाग्रजः निदाघार्कातपेतिग्मे छायाभिः स्वाभिरात्मनः आतपत्रायितान् वीक्ष्य द्रुमानाः व्रजौकसः हे स्तोककृष्ण हे अंशो श्रीदामन् सुबलार्जुन विशालर्षभतेजस्विन् देवप्रस्थवरूथप पश्यतैतान् महाभागान् परार्थैकान्तजीवितान् वातवर्षातपहिमान् सहन्तो वारयन्ति नः अहो येषां वरं जन्म सर्वप्राण्युपजीवनं सुजनस्येव येषां वै विमुखा यान्ति नार्थिनः पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्थि तोक्मैः कामान् वितन्वते एतावज्जन्मसाफल्यं देहिनामिह देहिषु प्राणैरर्थैर्धिया वाचा श्रेय एवाचरेत् सदा इति प्रवालस्तवक फलपुष्पदलोत्करैः तरूणां नम्रशाखानां मध्येन यमुनां गतः तत्र गाः पाययित्वापः सुमृष्टाः शीतलाः शिवाः ततो नृपस्वयं गोपाः कामं स्वादुपपुरजलं तस्या उपवने कामं चारयन्तः पशून् नृप कृष्णरामाबुपागम्य क्षुधार्ता इदमब्रुवन्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गोपीवस्त्रापहारो नाम 12 अध्यायः।